नमामि वरदे देवी मुण्डमाला विभूषणे रक्तधारा समाकीर्णे करकाञ्ची विभूषिते सर्वविघ्नहरे काली नमस्ते भैरवप्रिये नमस्ते दक्षिणामूर्ते काली त्रिपुरभैरवी भिन्नाञ्जनचय प्रख्ये प्रवीण शवसंस्थिते गलत्सनितधाराभि स्मेरानन सरोरुहे पीनोन्नतकूचद्वन्द्वे नमस्ते घोरदक्षिणे आरक्तमुखसन्ताभिर्नेत्रालीभिर्विराजिते शवद्वयकृतोत्वंशे नमस्ते मदविह्वले पञ्चासनमुण्डघटितमाला लोहितलोहिते नानामणिविशोभाढ्ये नमस्ते ब्रह्मसविते।